पारस्वसम्पूज्य। ॐ अपवित्रः पवित्रो वा सर्वावस्थान्तगतो विवाह स्मरेत् पुण्डिकाक्ष सौभाग्याः ब्रह्मा भयंकर। शुरू है। संग्रासन्यासति विघ्नानां समुच्चय ग्रन्थश्च कपिलो गजकण्ठः लम्बोदरश्च विष्णु विघ्नासो विनायकः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशतनयो पठिपुण्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लं वर्धनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपाशमन्तैः व्यासं वैष्णवप्राप्तं शक्तिभूतमखिलं सम्पदासरात्मजं वन्दे सुकान्तं तपोनिधं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वे ब्रह्मनिधे वसिष्ठाय नमो नमः तुर्चतुर्वदनो ब्रह्मा देवा हरिपरो सम्पूर्ण भगवान वादरायणातिमङ्गलं सम्पूर्णम्। अंगुष्ठाभ्यां नमः लिंग तर्जिभ्यां सा हुलुं मद्माभ्यां मकटहलंगनामकाभ्यां हुलुं कनिष्काभ्यां मकटमहलः अस्त्राय फट अमलांग हृदय हुलिंग शिरसे च हुलुं शिखाय मकटहलंग कब्जा हुलुं नत्रत्र मकटमहलः अस्त्राय फट। ओम भगवती कृष्ण। ओम ऐं क्लीं चामुण्डेस्त्राय फट ओम ऐं क्लीं चामुण्डेस्त्राय फट शताभिषेके पदं फट स्वाम पुष्पे राजार्थं पुष्पे पुष्पे महापुष्पे पुष्पाभिकरणं फट स्वाहा। ओम जटायुषमायुक्तं दुग्धशेखरं लोचनत्रय संयुक्तं पूर्णेन्दु सदृशाणामत्स्य पुष्पर्णाभां सुप्रतिष्ठां सुलोचनं नव्यौवनसम्पन्नं सर्वाभरणभूषितं सुचारुदर्शनं त्वदपि नोत्र तप्योदनं त्रिभङ्गस्थानं महिषासुरमर्दिनीं कपालं कीटकं घण्टां दर्पणं तर्जनी ध्वजं डमरुकं पाशं वामहस्ते सुविभृतिं शक्तिं चौमुद्गणं शूलं खड्गं वज्रांसकं तथा शङ्खं चक्रं शरं चैव दक्षिणेश्च बिभ्रति मदस्थानमैखग्नित्वदि शिरस्कं प्रदर्शयेत् शिरश्छेदो भवत्वदानं खर्पाणिनं हृदयशूलेन निर्विघ्नं निर्गतं तु विभूषितं रक्तरक्तीकिताङ्गश्च रक्तविस्फारितेक्षणं विशिष्टं नागपाशेन भ्रुकुटिकुटिलनाननं सपाशवामहस्तेन घृतकेश्च दुर्गयापमधुधिर्वक्तं च दिव्याः सिंहस्प्रदर्शयेत् दिव्याः अस्तु दक्षिणं पादं समं सिंहोपरिस्थितं किञ्चिदुर्धवं तथा वाममुष्टमश्चोपरि स्तूयमानं तदुपमरेः सन्वेशेतु प्रचण्डाः प्रचण्डा च चण्डरोगा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपाति चण्डिका आविशक्ति विरष्टा विशततं परिवेष्टितं चिन्तयेत् सत्तं दुर्गां धर्मकामार्षमोक्षदां इदं ध्यानपुष्पं साङ्गसायुधसौवाहं सपरिवाराय भगवते श्रीपुरीदुर्गादेव्यै नमः। ओम जस दर्शन मिच्छन्ति देवा स्वादिष्ट सिद्धये तस्येति परमेशायै स्वागतं स्वागच्छन्ति। ओम देवेश भुक्तुर्वे परिवार समन्विते यावत्कं पूजा स्वामी तावत्कं सन्निधेषु स्थिरा भव। ओम त्वमहिं मंगल रूपं हिं भगवत्या सदाभ्यः भगवत्या सुपाल्यो अस्मि सर्वसिद्धिप्रियक्षणे। ओम आसनं भासनं तुंगं मंगल्यं सर्वमंगले भजस्व जगतान माता प्रसीद जगदीश्वरी दमनजितासनं सांगसाय चौवाहं परिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोट परितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम गंगादि सलिलाधारं तीर्थमन्त्राभिमन्त्रितं दूर्यात्राश्रमहरणं ततपाद्यं सविद्यतामिदं पाद्यं साङ्गसायुधसौवाहं सपरिवाराय दक्षिणविनाशिन्यै महाघोरायै योगिनीकोटपरिमितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम तिल तेल समायुक्तं सुगंधित द्रव्य विनिर्मितं उद्धर्तनं इदं देवी गृहाणत्वं प्रसीद मे इदं उद्धर्तनं संग सायुध सौवाहन सौपरिवाराय भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम तिल तंडुल संयुक्तं कुश पुष्प समन्वितं सगंधं फल संयुक्तं मध्यग देवी गृहाण में एको अर्घ संग सायुध सौवाहन सौ परिवाराय दक्ष विनाशिनी महाघोराय ये योगिनी कोट परिताय भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम स्नानादिकं विधायापि यतः सुधीरवाप्ते इदम् ओम ह्रीं दुर्गे देवी प्रवृत्तामिदम् आचमन्नं संग सायुध सौवाहन सौ परिवाराय दक्ष विनाशिनी महाघोराय योग निकोट परिताये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। भोग वाला लो तो मनोज लियो तो बाबा। ओम स्नानादिकं पुनः कृत्वा पुनः शुद्धिरवाप्ते पुनराचमन्यम् ओम ह्रीं दुर्गे देवी प्रवृत्तामिदं पुनराचमन्यं संग सायुध सौवाहन सपरिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोट परिमितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम जगत पूज्ये त्रिलोकेशी सर्वदानव भंजनी अष्टार्घ गृहाणस्त्वं देवी विश्वार्तिहारी एक अष्टार्घ संग सायुध सौवाहन सपरिवाराय दक्षिण विनाशिन्यै महाघोरायै योगिनी कोट परितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम आत्रेय भारतीय गंगा यमुना च सरस्वती सरयुगी गंडकी श्वेता कावेरी कौशिकी तथा भोगपति च पाताले स्वर्गे मंदाकिनी तथा एता सुवंशो विश्वा भिंगारे अस्याप्यंतुते। ओम दुर्गा चंडेश्वरी चंडी बाराही कार्की तथा नारसिंही तथा काली इंद्राणी वैष्णवी तथा भद्रकाली विशालाक्षी भैरवी स्वरूपिणी एताः सुवंशो विश्वा भिंगारे अस्याप्यंतुते। ओम सिंधु भैरव सुवर्णाश्च ये हृदा भूमि विस्तृता सर्वे सुवंतो वित्त्वा भिंगारे अस्नाप्यन्तुते। ओम तक्षकाद्याश्च ये नागाः पाताल तलवासिनी सर्वे सुवंतो वित्त्वा भिंगारे अस्नाप्यन्तुते। ओम गृहारित्याः तथा नागाः करुणास्थितिस्तथा ऋषयो देवपुत्राश्च ये चान्ये देव्योन्यः सर्वे सुवंतो वित्त्वा भिंगारे अस्नाप्यन्तुते। ओम देवपुत्राश्च ये चान्ये देव्योन्यः सर्वे सुवंतो वित्त्वा भिंगारे अस्नाप्यन्तुते। ओम लवणेश्वर जलांतका समुद्रा सत्यवान्ये भिंगारे अस्नाप्यन्तुते। ओम हिरण्यवर्णस्य पावकाया सुजाता कश्यपो यासि इन्द्राग्निया गर्भे दधिरे विरूपास्तापध्वंसुनो भवन्तु। ओम अनंतादि महानागा दानवा राक्षसा से पिशाचा मुज्जका सिद्धा कुष्मांडा सत्रवा सगा जलेचरा भूमिचरा वायकाश्चरा जंतवा सर्वे सुमंतो विश्वा भिंगारे अस्नाप्यन्तुते। ओम जगत पूज्यते लोकेशी सर्वनामयि अष्टार्घ देवी विश्वाध्यानि ओम कुरुक्षेत्रं त्यागं च भटक्षाचंगकः गोदावरी बृहद् गंगा नर्मदा मरकंडिका सर्वान्ये तानि तीर्थानि भिंगारे अस्नाप्यन्तुते। ओम मंदाकिन्या सुयद्वारि सर्वपापहरं सुमं सर्वशोक समुद्रभूतं स्नानं भवन्तु तेन ते तानि भिंगार स्नान संग सायुध वाहन सपरिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोट परितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। भिंगार स्नान चलन है, अब अष्ट कलश स्नान होता है। ये एखन लॉकडाउन के पूजा सब देख रहा है बाबा नवमी के। ओम इमं ओम हिरण्यवर्ण सुचय पावकया सुजाता कश्यपो यासि इन्द्राग्निया गर्भे दधिरे विरूपास्तापगुं सौनां भवन्तु। ओम अनंतादि महानाग। ओम ओम हिरण्मय सुचा पापु यासा जासु किताब लाबऽ पड़त यौ, बिसरा जाइ छै कखनो कखनो किछु। ऑनलाइन छी बाबा। कोनो बात नहि छै, कखनो काल बिसरा जाइ छै किछु। ओम इमं मे गंगे जन जमुने सरस्वती सुतुधि अस्तु ओम सचदाः परुण्यासि कन्या मरुद्विदये वितस्याचार्य सुहास्यो मया। ओम सुरासत्वां विष्णु ब्रह्म विष्णु महेश्वराभ्योम गंगाम पूर्णेन आद्येन कलशेन तु। ओम मरुतस्वाभिषन्तु भक्ति मंत्रः सुरेश्वरी मेघाम परिपूर्णेन द्वितीये कलशेन तु। ओम सारस्वतेन तोयेन संपूर्णेन सुरोत्तमेन विद्याधराविष्टन्तु तृतीये कलशेन तु। ओम महो अर्णः सरोत्सति प्रचेति अतु केतुना धियो विश्वाह विराजति। ओम शक्राध्यास्तिभिष्टन्तु लोकपाला समागता सागरोदक पूर्णेन चतुर्थ कलशेन तु। ओम वारिणा परिपूर्णेन पद्मनेन सुगंधिना पंचमेन विष्टन्तु नागाश्च कलशेन तु। ओम हिम वनेम विकुटाध्याश्च विष्टन्तु पर्वता निर्झरोदक पूर्णेन षष्ठेन कलशेन च। ओम सर्व तीर्थाम पूर्णेन कलशेन सुरेश्वरीं सप्तमेन विष्टन्तु ऋष्यः सप्तखेचरा। ओम तन्नो देवीरविष्टयः आपो भवन्तु पीतये संयोर्विश्वन्तु नः। ओम बसवस्काम विष्टन्तु कलशेनाम अष्टमेन तु अष्टमंगल संयुक्ते दुर्गे देवी नमस्तुते। एकानस्कष्टे अष्टमं संग सासो वाहन परिवाराय दक्ष विनाशिने महाघोराय योगिनी कोटपवितये भद्रकाल्ये सर्वशक्ति स्वरूपिण्ये ओम भगवते श्री भूरि दुर्गा देव्यै नमः। ओम मधुपर्क महादेवी ब्रह्माद्यै कल्पितं तव मया निवेदितं भक्त्या गृहाण गिरिपुत्रिके एक मधुपर्क सांगसायुध परिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम स्नानादिकं पुरा कृत्वा पुनः शुद्धिरवाप्ते पुनराचमन्यम् ओम ह्रीं दुर्गे देवी प्रपूज्यताम्। इदं पुनराचमन्यं सांगसायुध परिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम मलयाचल संभूतं नानागंध समन्वितं शीतलं बहुलामोदं चन्दनं गृहीतामिदं इदं श्रीखण्ड चन्दनं सांगसायुध सौवाहन सपरिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम रक्तानुलेपनं देवी त्वं दिव्याः प्रकाशितं तद्गृहाण महाभागे शुभं देहि नमस्तुते। इदं रक्तचन्दनं सांगसायुध सौवाहन सपरिवारायै दक्ष विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम सिन्दूरं सर्वस्वाधीनाय भूखनाय विनिर्मितं गृहाण वरदे देवी भूखनानि प्रयच्छ मे। इदं सिन्दूराभरणं दक्ष विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ओम जपा पुष्प कुसुम शंका शंकाश्यपेय महादुतिं। ओम जपा पुष्प प्रभम रम्यम नारीबाल विभूषणं भासनं कुंकुमं रक्तं देवी दत्तं प्रपूज्यताम्। इदं कुंकुमाभरणं सांगसायुध सौवाहन सपरिवाराय दक्ष विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गा देव्यै नमः। ॐ अक्षतं धान्यजं देवी ब्रह्मणा निर्मितः पुरा प्राणदं सर्वभूतानां गृहाण वरदे शुभे। इदं अक्षतं साङ्गसायुर्सौवाहं स्वपरिवाराय भगवते श्री दुर्गादेव्यै नमः। इदं अक्षतं दक्ष विनाशिनी महागुरये योगिनी कोट परिताय भद्रकाले सप्तषष्टि स्वरूपिणी भगवते श्री दुर्गादेव्यै नमः। ओम चलत परिमला मोदं मत्तालिंगं संकुलम आनंद नंदनोद्भूतं दुर्गायै कुसुमं नमः। एतानि पुष्पाणि दक्षग विनाशिन्यै महागो एतानि पुष्पाणि संग साहिब सोवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोट परवितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम अमृतोद्भवं वृक्षं शंकरस्य सदा प्रियं पवित्रं ते प्रवक्ष्यामि बिल्वपत्रं सुरेश्वरी। एतानि बिल्वपत्राणि साङ्गसायुध सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम ब्रह्म विष्णु शिवादीनां द्रोण पुष्पसदा प्रियं तते दुर्गे प्रवक्ष्यामि सर्वकामार्थ सिद्धये। एतानि द्रोण पुष्पाणि साङ्गसाय सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम साक्षतां चोतमां मानां चन्दनां गुरुचर्चितां गृहाणत्वं महादेवी प्रसीद वरदा भव। इदं पुष्पमाल्यं स्थानेन एतानि पुष्पाणि साङ्गसाय सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम सौवर्णादि अलंकार ओम तंत संतान संयुतं कला कौशल कल्पितं सर्वंगाभरणं श्रेष्ठं वसनं परिधीयतां। ओम यामा चित्र महादेवो जगत् संहारकः सदा तस्येते परमेशायै कल्पयामुत्तरीयकं यथा भाग द्वितीय वस्त्रं सहित साङ्गसायुध सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम सौवर्णादि अलंकारं ओम सौवर्णादि अलंकारं कंकणादि विभूषणं हारकेयूरियुक्तानि निपुणानि ज्ञानमे इदम् अलंकरणं लक्षादिभरणं सिन्दूरादि सहित साङ्गसायुध सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम गुग्गुलं घृत संयुक्तं ओम गुग्गुलं घृत संयुक्तं नाना भक्ष्ये च संयुतं दशां गृहीतं धूपं दुर्गे देवी नमस्तुते। एक धूपः साङ्गसायुध सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। ओम मार्तंड मंडलांतस्थ चंद्रबिम्बाग्निते संविधानं देवी दीपोऽहं निर्मितस्य भक्तितः। एक दीपः साङ्गसायुध सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी दुर्गादेव्यै नमः। जे चीज के उसराबै छै तै दिस देखबै ने। ओम परमानंद सौरभ्यं परिपूर्ण दिगंबरं ओम परमानंद सौरभ्यं परिपूर्ण दिगंबरं गृहाण सौरभं दिव्यं कृपया जगदम्बिके। इदं सुगंधित द्रव्यं संसाय सौवाहन सपरिवाराय दक्षग विनाशिन्यै महाघोरायै योगिनी कोटपरितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री बूढ़ी। दुर्गा देव्यै नमः। ओम त्वम चंद्र सूर्य ज्योतखिन विद्युदग्नेः तथैव च त्वमेव जगतां ज्योतिर्दीपोऽहं प्रगृह्यताम्। एक कपूर दीप। ओम त्वम चंद्र सूर्य ज्योतखिन विद्युदग्नेः तथैव च त्वमेव जगतां ज्योतिर्दीपोऽहं प्रगृह्यताम्। एक कपूर दीपः साम्यकायुध सौवाहं सपरिवाराय दक्षिणाग्निनाथ महाघोरायै योगिनी कोट परिमितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम कर्पूरं कर्णाभ्यां संसार सारं भवं भवानी हृदयाय हृदयैकं नमामि। कपूर दीप साङ्गकायुध सौवाहं सपरिवाराय भगवते श्री भूरि दक्षिणाग्निनाथ महाघोरायै योगिनी कोट परिमितायै भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम ओम ऐं क्लीं क्लीं चामुण्डक्षेत्राय फट्। भूल गेलियै, चीनी राखि दियौ तऽ जे बायाँ हाथ में हाथ दाहिना हाथ। ओम ऐं क्लीं क्लीं चामुण्डक्षेत्राय फट्। ओम अहमत्प्रथम जारितस्य पुरुदेवेभ्यो मृतस्य नामयो मा ददाति स देव मावदः मन्नं मन्नं मन्दन्तु मयि। ओम दिव्यान्नं रसंयुक्तं नानाभक्ष्येष संयुतं चोपपेये समायुक्तं मन्नं देवी गृहाण मे। ओम नानाविधान रम्याणि स्वादुरान् रसवानि च मया दत्तानि गृहीतां नैवेद्यान् सुराचिते। ओम चतुर्मिदं गुज्जं देवी खड्वीर संयुतं सदा चित्तकर्मणं मिदमन्नं प्रयुज्यताम्। ओम पयः पृथिव्यां पयो औषधेषु पयो दिव्यन्तरिक्षे पयोधा पयस्वती प्रदिश सन्तु मज्जम्। ओम गव्यसविता पयोयुक्तं नानामधुर्मिश्रितं निवेदितं मया भक्त्या परमानन्दं प्रयुज्यताम्। ओम मोदकं स्वादु रुचिरं कर्पूरादिविनिर्मितं मिश्रनानाविधद्रव्ये प्रतिविद्यासमुद्रितम्। ओम अपूपान् च पक्वान् मण्डकावत्कानि च पायसापूपमन्नं च नैवेद्यं प्रतिविद्यताम्। ओम फलमूलानि सर्वाणि ग्रां रम्याणि यानि च नानाविधानि सुगन्धेन गृहाण देवीमाचरं वेदान् नैवेद्यान् मनसा समर्पयामि। साङ्गसाय सोमां च परिवाराय भवते श्री भूरि दुर्गा देव्यै नमः। ओम ताम्रपात्रे स्थितं सोधुं। ओम ताम्रपात्रे स्थितं सोधुं पयोगव्यमथाथवा नारिकेलोदकं गृहाण कांस्ये संकल्प्ये। ओम यदि वहन्त्वा सर्वो भ्राज्यमानार्थे स्वापिबन्तो मदिरं मधु तत्र सवाङ्गवङ्ग शिकुण्डवते इदं सुधाकल्पित द्रव्यं साङ्गसायुध सौवाहन सपरिवाराय भगवते श्री भूरि दुर्गा देव्यै नमः। ई भेलन मदिरा। ओम पानीयं शीतलं स्वच्छं कर्पूरादि सुवासितं भोजने कृते अस्मात् कृपया प्रयुज्यताम्। ओम आपो इष्टामयो भुवस्तानि ऊर्जे ददातन महेरणाय चक्षसे इदं पानार्थ जलं साङ्गसायुध सौवाहं सपरिवाराय दक्षविनाशिन्यै महाघोरायै योगिनी कोटिपरितये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम कर्पूरादीन द्रव्याणि सुगंधीन माहेश्वरी गृहाण जगताननाथे करोद्वर्तन हेतवे इदं करोद्वर्तं जलं साङ्गसायुध सौवाहं सपरिवाराय दक्षविनाशिन्यै महाघोरायै योगिनी कोटिपरितये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओम ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम द्रुपदादिमोच्चानः सिन्नः सनातो मलादिवः पूतं पवित्रेणेवाज्यमापः सुन्धन्तु मेन सह। ओम अमोद वस्तु सुरभि कृतमे तदनुत्तमं गृहाण आचमन्यं मया भक्त्या निवेदितम् इदम् आचमन्यं संगतायुध सौवाहं सपरिवाराय रक्षद्विनाशिन्ये महाघोरये योगिनी कोटप्रवितये भद्रकाल्ये सर्वशक्ति स्वरूपिण्ये ओं ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम स्निग्धमुखनं हृदयतमं दुषां शोभाकरं तव गृहतां कज्जलं सन्दो नेत्राञ्जय पार्वती। ओम समिधो अजनं कृदनं अतिनां घृतमग्ने मधुमत्तकिन्नमानः वाजवहनवाजिनं जातवेदो देवानां वक्षत् प्रियमासदर्थम् इदं कज्जलं सङ्गसायुधसौवाहं सपरिवाराय दक्षिणविनाशिन्यै महाघोरायै योगिनी कोटपवितये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओं ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम नेत्रत्रयं महामाये भूखयामलकज्जले सुतो वीरानजनैः जगदम्ब नमस्तुते। इदं सुगन्धम् इदं सौवीराञ्जनं सङ्गसायुधसौवाहं सपरिवारायै दक्षिणविनाशिन्यै महाघोरायै योगिनी कोटपरितये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओं ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम त्वरपादाम भोजनख दुत्तकारि मनोहरं मलत्तद्मिदं देवी मया दत्तं प्रविद्यताम् इदं मलक्षकं सङ्गसायुधसौवाहं सपरिवाराय दक्षिणविनाशिन्यै महाघोरायै योगिनी कोटपरितये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओं ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम वात आवातु भेषजं शम्भुर्मयो भृणो हृदे प्रणनायु खड्गं पितारिखत। ओम चामरं चमरी पुच्छं हेम दण्ड समर्पितं मयार्पितं राजचिह्नं चामरं प्रविद्यतां इदं चामरं साङ्गसायुधसौवाहं सपरिवाराय दक्षयज्ञविनाशिन्यै महाघोरायै योगिनी कोटपरितये भद्रकाल्यै सर्वशक्ति स्वरूपिण्यै ओं ह्रीं भगवते श्री भूरि दुर्गा देव्यै नमः। ओम वात आवात भेषज्वं शम्भुर्मयो भृणो हृदे प्रणनायु खड्गं पितारिषत्। ओम बन्ध बन्ध कृताकार मध्यदण्ड समन्वितं गृहतां व्यजनं दुर्गे देहस्वेदापनुत्तये इदं व्यजनं सङ्गसायुधसौवाहं सपरिवाराय दक्षयज्ञविनाशिन्यै महाघोरायै योगिनी कोटपरितये भद्रकाल्यै सर्वशक्ति।